श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरुवे नमः। सरस्वते नमस्तुभ्यं वरदे कामरूपिणीं विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। आथर्वणाभिधो वेदो धवलो मर्कटाननः अक्षमालान्वितो वामे दक्षे तुम्भधरः स्मृतः। नत्वा नरहरिं देवं सर्वविघ्नप्रणाशनं पिप्पलादप्रसादाच्च पठाम्याथर्वणे श्रुतिम्। ॐ शन्नो देवीरभीष्टया आपो भवन्तु पीतये संयोरभिस्रवन्तु नः आपः प्रणीत भेषजं वरुथं तन्वे मम ज्वक्च सूर्यं दृशे अप्सु मे सोम अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वसम्भुवम् ईशानावार्याणां क्षयन्तिश्चर्षणीनाम् अपोयाचामि भेषजम्। अम्बयो यन्त्यध्वभिर्जामयो अध्वरीयताम् प्रिञ्चदिर्मधुना पयः अमूर्या उपसूर्ये याभिर्वा सूर्यः सह तानो हिन्वन्त्वध्वरम् अपोदेवीरुपब्रुवे यत्र गावः पिबन्ति नः सिन्धोभ्यः कर्त्वम् हविः अप्स्वन्तरमृतमाप्सु भेषजम् अपामुत प्रशस्ति शश्व भवत वाजिनः। विद्मा शरस्य पितरम् पर्जन्यम् भूरिधायसम् विद्मो ह्यस्य मातरम् पृथिवीम् विश्वधायसम् ध्यायके परिणो नमाश्म भवत नस्तनूः विड्वीः वर्योराति रपद्वेषां ह्याकृधि वृक्षम् यद्गावा परिषस्वजाना अनस्फुरम् सरमर्चन्त्रुर्भुम् सरामस्मद्यावयादिद्युमेन्द्र शन्नो भवन्त्वप ओषधीरिमाः इन्द्रस्य वज्रो अपहन्तु रक्षसा आराद्विसृष्टा इषवः पतन्त्वस्मात् मदे शरपितरम् पर्जन्यम् भूरिरेतसम् तेनाते तन्वे शङ्करम् पृथिव्यान्ते निषेचनम् बहिष्टे अस्तु बालिते विद्मते शरपितरम् इन्द्रम् भूरिरेतसम् तेनाते तन्वे शङ्करम् पृथिव्यान्ते निषेचनम् बहिष्टे अस्तु बालिते विद्मते शरपितरम् वरुणम् भूरिरेतसम् तेनाते तन्वे शङ्करम् पृथिव्यान्ते निषेचनम् बहिष्टे अस्तु बालिते विद्मते शरपितरम् सूर्यम् भूरिरेतसम् तेनाते तन्वे शङ्करम् पृथिव्यान्ते निषेचनम् बहिष्टे अस्तु बालिते यदान्त्रेषु गविन्योर्यदवस्तावधि संसृतम् तेनाते तन्वे शङ्करम् पृथिव्यान्ते निषेचनम् बहिष्टे अस्तु बालिते प्रदेभिनद्विमेहनम् भक्तन्वेषन्त्या इव तेनाते तन्वे शङ्करम् पृथिव्यान्ते निषेचनम् बहिष्टे अस्तु बालिते यथिषुकापरपदवसृष्ठादितन्वनः एवाते मूत्रमुच्चिताम् बहिर्बालिति सर्वकम्। वषट्टे पूषण्यस्य सुव्रति मर्यमा होता कृणोतु वेधाः शिश्रतान्नायुतः प्रदाता विपर्वाणि जिहतान् सूतवाहु चतस्रो दिश प्रदिश चतस्रो भूम्या उत देवा गर्भन् समैरयन्तेऽव्युर्णो वन्तु सूतवे सोष्टा वृणोतु योनिङ्घापयामसि शतया सूषणे त्वमभत्वम् विष्कले सृजा नेवस्नावसु न पर्वसु न केशेषु न खेषु च अवैतु वृष्णिषेवलन्सु नेजराय वत्तवे नेव मांसेन पीबसि नेव गश्मिं शनायतम् अवजरायुपद्यताम्। हरिः ओम्।